नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। अद्य आरभ्यते आश्विननवरात्रः। हिमसंस्कृतपरिवारपक्षतः आश्विननवरात्रस्य हार्दिक्यः शुभकामनाः। नवरात्रे शक्तिपीठाः विविधवर्णस्य पुष्पैः प्रकाशैः च अलङ्कृताः सन्ति। नवरात्रे मन्दिरेषु मातृदेव्याः विशेषपूजा भविष्यति। जमैका देशस्य प्रधानमन्त्री एण्ड्रयू होल्नेस् वाराणसीं गतवान्। वाराणस्यां सः भगवतः बुद्धस्य प्रथमप्रवचनस्थानं सारनाथं गतवान्। अस्मिन् अवसरे राज्यपालः आनन्दीबेन पटेलः, राज्यस्य वित्तमन्त्री सुरेश खन्ना च तेन सह उपस्थिताः आसन्। कम्बोडिया देशे फर्जी एजेण्ट् माध्यमेन साइबर अपराधेषु संलग्नाः 67 भारतीयनागरिकाः भारतीयदूतावासेन उद्धारिताः। प्रधानमन्त्री नरेन्द्रमोदी इत्यस्मै प्राप्तानाम् उपहाराणाम् ई-नीलामी इत्यस्य तिथिः अक्टोबर् मासस्य 31 दिनाङ्कपर्यन्तं विस्तारिता। अवधेयं वर्तते यत् इयं तिथिः मूलतः सितम्बर् मासस्य 17 दिनाङ्कतः 2 अक्टोबर् पर्यन्तं निर्धारिता आसीत्। अस्यां प्रक्रियायां भागं ग्रहीतुमिच्छुकाः जनाः आधिकारिकजालपुटके pmmentos.gov.in इत्यस्य माध्यमेन पञ्जीकरणं कृत्वा भागं ग्रहीतुं शक्नुवन्ति। इस्रायेलदेशेन संयुक्तराष्ट्रसङ्घस्य महासचिवस्य एण्टोनियो गुटेरेस् इत्यस्य देशे प्रवेशे प्रतिबन्धः कृतः। संयुक्त अरब अमीरातस्य शारजाहनगरे अद्य ICC महिलानां T20 विश्वचषकस्य नवम संस्करणम् आरभ्यते। भारतम् अक्टोबर् मासस्य 4 दिनाङ्के न्यूजीलेण्ड् विरुद्धं प्रथमां प्रतिस्पर्धां खेलिष्यति। अस्यां स्पर्धायां 10 दलाः भागं गृह्णन्ति। अवधेयं वर्तते यत् इयं स्पर्धा अक्टोबर् मासस्य 3 दिनाङ्कात् 20 दिनाङ्कपर्यन्तं भविष्यति। इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।